देवं आत्मानि च सम्प्रोक्ष्य ओम गणानां त्वा गणपतिं हवामहे गं कवीनां वस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिषेदसादनं श्रीमहागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि श्रीमहागणाधिपतये नमः। श्री महागणाधिपतये नमः आवाहयामि आवाहनं समर्पयामि। ओम आपो इष्टाम यो भवहातान ऊर्जदातना महेरणा इचक्षसे योवस्योतमोरदहातस्य बाजे देनः उशतेरव मातरः तस्मा अरङ्गमा वैशक्ष्या जनमदा आपो जनयता जनः। श्री महागणाधिपतये नमः। शुद्धोदक स्नानं समर्पयामि। ओम अभिवस्त्रासो वसनान्य शाविदेनु सुदगा पूजमानः अभिचन्द्रावर्तमेन हृण्याभ्यस्मान् रत्नो देवसोमा। श्री महागणाधिपतये नमः। वस्त्राग्दम् अक्षतान् समर्पयामि वस्त्रैक्मं समर्पयामि। यज्ञोपवेतं परमं पवित्रं प्रजापतेर्यः सहजं प्रस्तादो आयुषमग्र्यं प्रथमं शुभ्रं यज्ञोपवेतं परमस्त्यजः। श्री महागणाधिपतये नमः। यज्ञोपवेतार्थं यज्ञोपवेतं समर्पयामि। गन्धद्वारान्तरादर्शां नित्यपुष्टाङ्गरेषिणीं ईश्वरीगं सर्वभूतानां तामिहोपफये श्रियं। श्री महागणाधिपतये नमः। दिव्यश्री चन्दनं समर्पयामि।